ओम श्री गणेशाय नमः। ओम श्री आदित्याय नमः। अथ श्री आदित्य हृदय स्तोत्रम्। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन्वस्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु
सर्वेषु परमप्रभुः एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षम् अवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमात् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामम् अगस्त्यो भगमास्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः
नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षम् अवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमात् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामम् अगस्त्यो भगमास्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन्वस्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्
तपनो हस्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथा गतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षम् अवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमात् सर्वयत्नेन महता वृतस्तस्य वधे भवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्यप्रोक्तं श्री आदित्यहृदयस्तोत्रं श्री आदित्यार्पणमस्तु। ॐ घृणिसूर्याय नमः। अथ श्री दक्षिणकाली कवचं भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्
कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो
इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं
योनिमण्डलदेवता ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातो पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातो बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं
न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी। कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी। उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा। घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो। मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा। ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी च कटिं पातु तथैव जानुयुग्मकम्। अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो। तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो। इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति। तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा। तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया। यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं। न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी। कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी। उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा। घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो। मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा। ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी च कटिं पातु तथैव जानुयुग्मकम्। अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो। तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात्।
दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात् दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं
वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातो पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातो बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुं श्रीदेव्युवाच
शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकञ्च जलाधिकात् दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देवदक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित् भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवी कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत् कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातु तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः
हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदातनुं। श्रीदेव्युवाच शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महात्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी काली मे पुरतः पातो पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातो बलाका बाहुयोग्मकं मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं कौमारी च कटिं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन् सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातो साधकञ्च जलाधिकात् दक्षिणाकालिका देवी व्यपकत्वे सदावतो इदं कवचम् अज्ञात्वा यो जपेद्देव दक्षिणां न पूजाफलमाप्नोति विघ्नस्तस्य पदे पदे कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। श्रीकालीकुलसर्वस्वी दक्षिणकालिका कवचं श्रीकालिकार्पणमस्तु।